अथ 23 सर्गः। निमित्तानि निमित्तज्ञो दृष्ट्वा लक्ष्मणपूर्वजः सौमित्रिम् सम्परिष्वज्य इदम् वचनमब्रवीत्। परिगृह्योदकम् शीतम् वनानि फलवन्ति च बलौघम् संविभज्येमम् व्यूह्य तिष्ठेम लक्ष्मण। लोकक्षयकरम् भीमम् भयम् पश्याम्युपस्थितम् प्रबर्हणम् प्रवीराणाम् वृक्षवानररक्षसाम्। वाताश्च कलुषावान्ति कम्पते च वसुन्धरा पर्वताग्राणि वेपन्ते पतन्ति च महीरुहाः। मेघाः क्रव्यादसङ्काशाः परुषाः परुषस्वनाः क्रूराः क्रूरम् प्रवर्षन्ति मिश्रम् शोणितबिन्दुभिः। रक्तचन्दनसङ्काशा सन्ध्या परमदारुणा ज्वलतः प्रपतत्येतदादित्यादग्निमण्डलम्। दीनादीनस्वराः क्रूराः सर्वतो मृगपक्षिणः प्रत्यादित्यम् विनर्दन्ति जनयन्तो महद्भयम्। रजन्यामप्रकाशस्तु सन्तापयति चन्द्रमाः कृष्णरक्तांशुपर्यन्तो लोकक्षय इवोदितः। ह्रस्वो रूक्षो प्रशस्तश्च परिवेशस्तु लोहितः। आदित्ये विमले नीलम् लक्ष्मण दृश्यते रजसा महता चापि नक्षत्राणि हतानि च। युगान्तमिव लोकानाम् पश्य शंसन्ति लक्ष्मण। काकाश्येनास्तथा नीचा गृध्राः परिपतन्ति च। शिवाश्चाप्यशुभान्नादान्नदन्ति सुमहाभयान्। शैलैः शूलैश्च खड्गैश्च विमुक्तैः कपिराक्षसैः भविष्यत्यावृता भूमिर्मांसशोणितकर्दमा। क्षिप्रमद्यैव दुर्धर्षाम् पुरीम् रावणपालिताम् अभियामजवेनैव सर्वैर्हरिभिरावृताः। इत्येवमुक्त्वा धन्वी स रामः सङ्ग्रामधर्षणः। प्रतस्थे पुरतो रामो लङ्कामभिमुखो विभुः। स विभीषणसुग्रीवाः सर्वे ते वानरर्षभाः। प्रतस्थिरे विनर्दन्तो धृतानाम् 200 वधे। राघवस्य प्रियार्थम् तु सुतराम् वीर्यशालिनाम् हरीणाम् कर्मचेष्टाभिस्तुतोष रघुनन्दनः। इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये युद्धकाण्डे 23 सर्गः।